शाश्वत अन्नपूर्णादेव्यै नमः। पुष्पमालिकां समर्पयामि रक्ताक्षतैः स्वां परिपूजयामि मुक्ताफलैर्वासैप्रवालैः अकणितैति वै युगादिभिर्वा काश्मीरपङ्काकितन्तण्डुलैर्वाह महाकाली महालक्ष्मी माधुरी राजाश्री बालासुन्नपूर्णादेवी नमः। रक्ताक्षतान् समर्पयामि अधाङ्गपूजाम्। ओम ऐं ह्रीं श्रीं चतुराय नमः पादौ पूजयामि। ओम ऐं ह्रीं श्रीं सुभद्राय नमः गर्भं पूजयामि। ओम ऐं ह्रीं श्रीं कान्त्यै नमः जैने पूजयामि। ओम ऐं ह्रीं श्रीं सुमङ्गलाय नमः जाने पूजयामि। ओम ऐं ह्रीं श्रीं भद्रकाली नमः ओम पूजयामि। ओम ऐं श्रीं कमलन्यै नमः पूजयामि। ओम ऐं ह्रीं शिवाय नमः शिखनाभिं पूजयामि। ओम ऐं ह्रीं श्रीं शिवाय नमः नाभिं पूजयामि। ऐं ह्रीं श्रीं क्षमाय नमः।